अल्पमूल्यता किमर्थम्? एकदा धेन्वाः विक्रयणार्थं शिवः साप्ताहिकवाणिज्यस्थलं गतवान्। सः धेन्वाः प्रशंसां कुर्वन् ग्राहकान् वदति स्म, एषा उत्तमा धेनुः इति दर्शनमात्रेण एव ज्ञायते। शरीरलक्षणानि एव एतस्याः उत्तमकुलजातत्वं ख्यापयन्ति इति। अन्यग्रामात् आगतः विष्णुः समययापनार्थं साप्ताहिकवाणिज्यस्थले अटन् आसीत्। सः शिवेन कृतां धेन्वाः प्रशंसां श्रुत्वा अपृच्छत्, किं मूल्यम् एतस्याः इति। 1,000 रूप्यकाणि, शिवः अवदत्। एषा धेनुः सहस्राधिकरूप्यकमूल्यम् अर्हति एव इति विष्णुः जानाति स्म। धेनुक्रयणेच्छा तु तस्य न आसीत्, अतः विक्रेता यावत् अल्पमूल्यं न अङ्गीकुर्यात् तावता मूल्येन विक्रयणं प्रार्थनीयम् इति विचिन्त्य सः अपृच्छत्, किम् एषा 500 रूप्यकैः विक्रीयते इति। शिवः विष्णुं सकृत् नखशिखान्तं दृष्ट्वा, अस्तु, तेनैव मूल्येन दीयते, दीयतां 500 रूप्यकाणि इति अवदत्। विष्णुः शिवाय 500 रूप्यकाणि दत्तवान्। तावता तस्य मनसि सन्देहः उत्पन्नः, सहस्राधिकमूल्यकधेनुः किमर्थं वा एतेन एतावता अल्पमूल्येन विक्रीयते इति। अतः सः शिवम् अपृच्छत् एव, सहस्राधिकरूप्यकैः विक्रेतुं योग्या एषा भवता किमर्थम् एवम् अल्पमूल्येन विक्रीयते इति। तदा शिवः विष्णुना दत्तं धनं कोशे स्थापयन्, या धेनुः मम न, सा येन केनचित् वा मूल्येन विक्रीता चेदपि मम लाभः एव खलु इति वदन् ततः धावन् जनानां मध्ये कुत्रापि अदृश्यः अभवत्। एतत् श्रुत्वा शिवस्य व्यवहारं च दृष्ट्वा विष्णुः नितरां खिन्नः। वञ्चकः तु माम् अवञ्चयत्। यदि एषा धेनुः गृहं प्रति नीयते तर्हि चौर्यारोपः अपि सम्मुखीकरणीयः भवेत् इति विचिन्त्य सः धेनुं तत्रैव परित्यज्य गृहम् आगतवान्।